इदानीं राज्ञः समीपं कस्य समीपं राज्ञः समीपं समासविधायकानि सूत्राणि पूर्वमेव पठितानि श्रुतं खलु राज्ञः समीपं लौकिकः गृहः राजन्नस् उपः अलौकिकः समासः प्रातिपदिकसंज्ञा विभक्तिलोपः उपसर्जनसंज्ञा पूर्वप्रयोगः किं जातम् उपराजन् उपराजन राजन शब्द सरदादिगणे नास्ति तत्प्रत्यय विधायक द्वितीय विधि सूत्र अन पंचम एक अभ्यपदम प्रतिपदमिदं सूत्रम द्विपदमिदं सूत्रम राजा सखी भ्रष्टाचि तस्मात् कर्त आयाति अव्ययी भावे सर्व प्रवृत्ति व्यय तस्मात् अव्ययी भावे आयाति अत्र आगते अव्ययी भावः भवति समासान्ताः तद्धिताः न्या प्रातिपदिकात् प्रत्ययः परश्च तेषाम् अधिकारः अस्ति एव समासान्ताः तद्धिताः न्या प्रातिपदिकात् प्रत्ययः परश्च एतेषाम् अधिकारः अस्ति राजा सखी भ्रष्टाचि तस्मात् कर्त आयाति अव्ययी भावे सर्व प्रवृत्ति व्यय तस्मात् अव्ययी भावे सप्तम व्यंतम आयाति अत्र आगत्य पंचम व्यंतर विपरिणामः भवति अव्ययी भावः वदन विशेषणम् अस्ति अनः विशेष्यम् अस्ति अव्ययी भावः विशेषणे तदन्त विधि विशेषणे तदन्त विधि तर्हि अनन्तात् अव्ययी भावः कार्तः भविष्यति अनन्तात् अव्ययी भावः समासान्तः तद्धित संज्ञकश्च तस् प्रत्ययः भवति कार्ताभूत् वृद्धम् अत्र पश्यामः अन्नन्तम् अन्नन्तः अपेयि भावः अस्ति न वा अन् अन्तेयस्य तर्हि अन्नन्तः अपेयि भावः अस्ति तादृशात् अन्नन्तात् अपेयि भावात् परः समासान्तात् तद्धित संज्ञकश्च तत् प्रत्ययः अभूत् वृद्धम् तर्हि तत्र किं शिष्यते अ उपराजन् अ उपराजन् अ वृद्धं वा अत्र भसंज्ञा अपि अस्ति का संज्ञा भसंज्ञा यचिवम् वृद्धम् यादिषु अजादिषु आसर्वनाम स्थानेषु कप्रत्यावधिषु पूर्वं भसंज्ञं तर्हि भसंज्ञा अपि अस्ति अत्र अतः भसंज्ञा अस्ति अतः अत्र किलोपं विधातुं सूत्रमागतम् अत्र नष्टद्धिते किं सूत्रं नष्टद्धिते किलोपविधायकं विधिसूत्रं किलोपविधायकं विधिसूत्रं नष्टद्धिते सूत्रं वृद्धं वा नः षष्ट्येकवचनान्तं तद्धिते सप्तम्येकवचनान्तं द्विपदमिदं सूत्रं नष्टद्धिते इति सूत्रं वृद्धं वा अल्लोपो नः इत्यस्मात् लोपः भस्य अधिकारः अस्ति वृद्धं वा तेः इत्यस्यापि तेः सूत्रमेव अस्ति तेः सूत्रात् तेः अल्लोपो न इत्यस्मात् लोपः भस्य अधिकारः अत्र नापेक्षितः वृद्धं वा अपि च षष्ठा तेः सूत्रमस्ति अङ्गस्य अधिकारः वृद्धम् अत्र चिन्तनं कुर्मः भस्य भासंज्ञकस्य अङ्गस्य भासंज्ञकस्य अङ्गस्य तेः लोपः भवति भासंज्ञकस्य अङ्गस्य तेः लोपः भवति कीदृशस्य भासंज्ञकस्य अङ्गस्य तर्हि नः नान्तस्य नकारान्तस्य तर्हि नकारान्तस्य भासंज्ञकस्य अङ्गस्य तेः लोपः भवति तद्धिते कार्तावु नकारान्तस्य भासंज्ञकस्य अङ्गस्य तेः लोपः भवति तद्धिते कार्तावु नकारान्तस्य भासंज्ञकस्य अङ्गस्य तेः लोपः भवति तद्धिते वृद्धं वा अत्र तद्धितमस्ति न वा नकारान्तं भासंज्ञकम् अङ्गमस्ति एव तेः लोपः तर्हि किं भविष्यति वर्णसम्मेलने उपराज स्वाधिकारी कुर्मश्चेत् किं रूपं भविष्यति उपराजम्
किंचिदम उपराजम उदम एम आत्मनि इति आत्मनि इति नाम आत्म विषय आत्मनि इति इति विग्रह मतलब कस्मिन् अर्थे समासः विभक्ति अर्थे समासः अभूत् प्रातिपदिक संज्ञा विभक्ति लोपः उपसर्जन संज्ञा पूर्व प्रयोग किं जातं वदन्तु अधि आत्मन एकवेणचित् अनन्यादेशः बुद्धं खलु अध्यात्मन नष्ट दिते तेन मिट्टी किलो का भविष्य थी ना बात अच्छा अनंतम अस्ति किधर समस्ति अनंतम अतः अनंत से तेन मिट्टा मतलब वहाँ नष्ट दिते तेन ना किलो का तेरा अध्यात्म आ वर्ण सम्मिलने बुद्धम स्वाधिकारी गुरुमस्ते अध्यात्म अध्यात्म मित्र से अर्थ का भूत आत्मनि आत्म विषय बुद्धम बुद्धमा